व्याख्या मुद्रां कर सरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिक रुचिरे पुंडरीके निषण्णः अम्लानः श्रीरमृत विशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघ महिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य विचारः चलति। तत्रापि दिनद्वयादेव अतिशायने त्वमिष्ठनौ इति सूत्रस्य विचारः प्रवर्तते। अत्र विचारः भवति यत् अतिशायन शब्देन प्रकृत्यर्थगत क्रियाविधान भवति अथवा किमपि अन्यत् भवति इति विषये तत्र विचारः प्रवर्तते। अतएव अत्र उच्यते अथवा क्रियाभिधीयते। अत्र अतिशायन पदेन अत्र क्रियायाः कथनं भवति। कैयटः कथयति अतिशायन इत्यत्र भावे ल्युट् प्रत्ययः। अतिशयनम या अति एवं रूपेण अत्र भावे ल्युट् प्रत्ययः भवति। भाष्यकारः अत्र विचारयति क्रियाभिधीयते यद् भवान् कथयति तदा एवमपि लिंगवचनानि न सिद्ध्यन्ति। लिंगवचनानां सिद्धिः अत्र न भवितुमर्हति। कथमिति आश्रयतः तदा कथयति एवं नास्ति। लिंगवचनानि सिद्ध्यन्ति। कथं सिद्ध्यन्ति? आश्रयता लिंगवचनानि सिद्ध्यन्ति ते भविष्यन्ति। एवमपि द्विवचनं प्राप्नोति। यश्च हि अतिशेते यश्चातो अतिशय्यते उभौ तौ तस्य आश्रयो भवता इति अत्र द्विवचनं प्राप्नोति। यतोहि अत्र द्वित्वविवक्षा वर्तते। प्रथमः यः अतिशेते द्वितीयश्च यः अतिशय्यते उभौ तौ अत्र तस्य आश्रयो तत्र अतिशयनस्य आश्रयो भवता अत्र द्विवचनं प्राप्नोति। उच्यते अत्र दोषः नास्ति। नैष दोषः। कथं दोषः नास्ति? अत्र शेतिः अकर्मकः। शिङ् धातुः अकर्मकः वर्तते। उच्यते भवतु नाम शिङ् धातुः अकर्मकः, किन्तु एवं दृश्यते अकर्मकः अपि धातवः यदा सोपसर्गाः भवन्ति तदा सकर्मकाः भवन्ति। अकर्मकाः अपि धातवः सोपसर्गाः सकर्मकाः भवन्ति। यथा भू धातुः अकर्मकः किन्तु अनुशब्देन अनु उपसर्गेण उपसृष्टा सा अनुभवति। अत्र तत्र अयम् अनुपूर्वकः भू धातुः सकर्मकः भवति। कर्मापदिष्टः विधयः कर्मस्थभावकानां कर्मस्थक्रियाणां वा भवन्ति कर्तृस्थभावकश्च शेतिः। उच्यते कर्मापदिष्टाः विधयः। ये विधयः सन्ति ते कर्मापदिष्टाः भवन्ति। कर्मस्थभावकानां कर्मस्थक्रियाणां भवन्ति।
कुत्र भवन्ति ते विधयः कर्मस्थभावकानां कर्मस्थक्रियाणां वा भवन्ति कर्मापदिष्टाः विधयः। अयं शीङ् धातु कीदृशः वर्तते कर्तृस्थभावकश्च वर्तते कर्तरि एव तस्य स्थितिः वर्तते कर्मणि नास्ति। अत्र कैयटः अपि कथयति अकर्मका अपि धातवः सोपसर्गाः सकर्मकाः भवन्ति इति कथनस्य विषये तत्र कैयटः कथयति अर्थान्तरवृत्तित्वात् अर्थात् यस्मिन् अर्थे तस्य धातोः पाठः वर्तते यदा सा सोपसर्गः भवति तदा सः धातुः सकर्मकोऽपि जायते। अतएव अत्र तथा उपदिष्टम्। कर्मापदिष्टा इत्यस्य किं तात्पर्यं भवति कर्मापदिष्टाः विधयः। कर्मापदिष्टा इति विषय विधयः इत्यस्य तात्पर्यम् अत्र कैयटः कथयति अतिशय क्रिया कर्तरि एव समवेता न तु कर्मणि इति कर्माश्रय लिंग संख्या भावः इत्युक्तं पूर्वमेव। अतिशय क्रिया कर्तरि एव समवेता न तु कर्मणि समवेता अतः कर्माश्रय लिंग संख्याद्य भावः स्यात् तत्र तस्य प्रवृत्तिर्न स्यात् इत्यर्थः इत्युक्तं वर्तते। कर्मापदिष्टा इत्यत्र द्विवचनम् इह कर्मापदिष्टः विधिः कर्माश्रित्य तस्य कथितत्वात्। अत्र यद् उक्तं भगवता भाष्यकारेण आश्रयतः लिंगवचनानि इत्यस्य किं तात्पर्यम् एतस्य तात्पर्यं कैयटः कथयति आश्रयतः लिंगवचनानि यत् पूर्वं कथितं वर्तते तद्विषये एवं वक्तव्यम् अस्ति समवायाश्रयः गृह्यते न तु निर्वर्तकः अर्थात् लिंगमपि वचनमपि समवाय संबन्धेन तत्र आश्रय वर्तते अतएव समवायाश्रतः गृह्यते न तु निर्वर्तकः तस्य निर्वर्तकः नास्ति इत्यर्थः। एवं एतस्य व्याख्यानं कृतवान् कैयटः। अग्रे अत्र विषये विचारयति भाष्यकारः अथ यद्देव द्वितीयान्तात् उत्पत्तिः प्रथमान्तात् वा स्वार्थिकः अथापि गुणः अभिधीयते। अर्थात् अत्र पक्षद्वयं सम्पादितम्। प्रथमः पक्षः यः वर्तते अत्र क्रिया विधीयते यद्यपि अत्र लिंगवचनानि न भविष्यन्ति कर्तृस्थभावकत्वात् आश्रयतः लिंगवचनानि भविष्यन्ति इत्युक्तं तेन आश्रयतया यदा कर्मणः प्रतीतिः भवेत् तदा तथा भवितुमर्हेत् इति अयं विषयः अत्र समागतः। तो अयं शीङ् धातुः अत्र कर्तृस्थभावकः कर्मस्थभावको वा इति पक्षद्वयम् अत्र उपात्तम्। तो अथ यद्येव द्वितीयान्तात् उपपत्तिः प्रथमान्तात् वा स्वार्थिकः अत्र अथापि गुणः अभिधीयते अर्थात् द्वितीयान्तात् उत्पत्तिर्भवतु वा प्रथमान्तात् वा उत्पत्तिर्भवतु वा एतस्य तमपादि प्रत्ययस्य अथापि गुणस्य अभिधानं भवत्येव। अथापि क्रिया किं गतमेतत् एतः सूत्रेण यदा गुणः विधीयते तदा अत्र द्वितीयान्तात् उत्पत्ति प्रथमान्तात् स्वार्थिकः अथापि गुणः अभिधीयते। अथापि क्रिया यदा क्रिया विधीयते तो किं गतम् एतः सूत्रेण आहोषित अन्यतरस्मिन् पक्षे भूयः सूत्रं कर्तव्यं किं करणीयम् अत्र एवं भूता काचन जिज्ञासा अत्र प्रकटिता भगवता भाष्यकारेण। भाष्यकारः तस्य समाधानं कथति गतम् एतत्सूत्रेणैव सर्वं गतं कथं यदा तावत् द्वितीयान्तात् उत्पत्तिः प्रथमान्तात् वा स्वार्थिकः तदा कृत्य लुटो बहुलम् इत्यनेन अत्र ल्युट् प्रत्ययः वर्तते अतिशायने इत्यर्थे। यदा गुणः अभिधीयते तदा न्यायसिद्धमेव यदापि क्रिया तदापि न्यायसिद्धमेव अथवा अतिशाययति इति अतिशायनम् अत्र अतिशायति इति अतिशायनम् अत्र अतिशायति इति विषये अत्र ल्युट् प्रत्ययः अत्र भवति कर्तरि ल्युट् प्रत्ययः इति बाहुल्कात् इति उक्तं वर्तते। तस्य किं तात्पर्यं भवति अत्र अतिशाययति इति भवान् वदति
तो कश्चन प्रयोजकः वर्तते, कश्चन प्रयोज्यः वर्तते। तो अत्र प्रयोज्यार्थः कः स्यात्? यत्र भवान् अतिशाययति इति अतिशायनम् इति भवान् वदति, बाहुल्कात् कर्तरि ल्युट् प्रत्ययं साधयति भवान्, तदा उच्यते गुणाः गुणिनं प्रयोजयन्ति। अत्र प्रयोज्याः गुणाः, प्रयोजकाः गुणाः, प्रयोज्यः भवति गुणी, तो गुणाः गुणिनं प्रयोजयन्ति। गुणी वा गुणान् प्रयोजति, कदाचित् गुणी तत्र गुणान् प्रयोजति। अत्र प्रश्नः भवति, कः पुनः इह शेत्यर्थः? अत्र शिङ् धातोः अर्थः कः स्यात्? यस्य विषये भवान् अत्र अर्थद्वयं प्रयोजयति। उच्यते इह यः यत्र भवति शेते असौ तत्र गुणाश्च गुणिनि शेरते। इह यः यत्र भवति, इह एतस्मिन् अस्ति यः किंचिदपि विधानं यत्र भवति शेते अशौ तत्र गुणाश्च गुणिनि शेरते। तो शेते अशौ तत्र गुणाश्च गुणिनि शेरते। तो यह च यत्र भवति शेते असौ, अर्थात् शिङ् धातु यत्र यस्मिन् स्तरे भवति तस्मिन् स्तरे गुणाः गुणिनि शेरते। गुणाः गुणिनि शेरते अर्थात् गुणिनि ते गुणाः भवन्ति, आश्रिताः भवन्ति। अतएव उच्यते शेत्यर्थः कारितार्थो वा निर्देशोऽयं समीक्षितः। शेत्यर्थे नास्ति वक्तव्यं, कारितार्थं ब्रवीमिते। गुणी वा गुण संयोगात् गुणो वा गुणिना यदि अभिव्यज्येत संयोगात् कारितार्थो भविष्यति। किं तात्पर्यम् एतस्याः कारिकायाः? शेत्यर्थः कारितार्थः निर्देशोऽयं समीक्षितः। अत्र शिङ् धातोः यः अर्थः, अतः कारितार्थः अर्थात् प्रयोज्यार्थः यः वर्तते। उभयोः अत्र यः निर्देशः सः समीक्षितः वर्तते। कथं? शेत्यर्थे नास्ति वक्तव्यम्। अत्र शिङ् धातोः यः अर्थः अत्र वर्तते तन्न वक्तव्यं, तस्य आवश्यकता नास्ति। फलतः अत्र कारितार्थं ते ब्रवीते, तुभ्यं कारितार्थं ब्रवीमि, कथयामि। गुणी वा गुण संयोगात् गुणो वा गुणिना यदि, यदा गुणी गुण संयोगात् वर्तते अथवा गुणिना सह गुणः वर्तते तदा संयोगात् तत्र अभिव्यज्येत संयोगात्, तत्र संयोगात् अभिव्यज्यते, तत्र कारितार्थः भवति, कारितार्थः भविष्यति इत्येव रूपेण उक्तं वर्तते। एतस्य तात्पर्यम् अत्र कैयटः कथयति सम्पूर्णस्य एतस्य पूर्वकथितस्य महाभाष्यग्रन्थस्य। ल्युट् भविष्यति यत् उक्तं पूर्वं वर्तते। ल्युट् भविष्यति इति अत्र आगतम्। अत्र कृत्य लुटो बहुलम् इत्येवम् अत्र ल्युट् भविष्यति। कस्मिन् अर्थे भविष्यति था पूर्वमेव अस्माभिः उक्तं, बाहुल्कात् कर्तृर्थे भविष्यति। अतएव कर्तृसाधना। प्रयोज्यार्थः कः स्यात्? अचेतनत्वात् गुणानां प्रयोजकत्वान् उत्पत्तिं मन्यते इति कथितं वर्तते। अतएव अत्र प्रश्नः भवति, तद उच्यते गुणाः गुणिनं प्रयोजयन्ति। अस्माभिः प्रकृष्टैः त्वम् अतिशेष्वेति तत्समर्थाचरणलक्षणश्च अतिरेणाभिप्रयोजकव्यवहारः इति कारके करक प्रकरणे प्रतिपादितम्। अस्माभिः प्रकृष्टैः त्वम् अतिशेषे इति तात्पर्यं वर्तते। त्वं कथम् अतिशेषे? अस्माभिः प्रकृष्टैः। तो एवं रूपेण एतस्य व्यवहारः भवति। तत्समर्थाचरणलक्षणश्च अचेतनानां विप्रयोजकव्यापारः जायते। एवं रूपेण अत्र प्रतिपादितमस्ति तत्र कारकप्रकरणे।
कः पुनः इह शेत्यर्थः इति यः प्रश्नः अत्र भाष्ये गतः, तत्र कः पुनः शेतेः, कः पुनः इह शेत्यर्थः इति यः प्रश्नः अत्र संजातः, तत्र प्रश्नः कथं संजातः? यतो हि अयं शिङ् धातुः अकर्मकः इति कृत्वा एवं भूतः प्रश्नः। तत्र समाधानमपि जातम्। इह यः यत्र भवति शेते असौ तत्र गुणाश्च गुणिनि शेरते। तस्य तात्पर्यम् अत्र कथयति यत् अत्र गुणेन शेरते अवतिष्ठन्ते इत्यर्थः। तान् गुणान् गुणी अतिशाययति। गुणी गुणान् अतिशाययति। अतिशायति नाम अतिशयेन अवस्थापयति इत्यर्थः। पूर्वं गुणानां प्रयोजकत्वम् उक्तं, पश्चात् गुणिनः। अर्थात यह अत्र भवति शेते असौ गुणाश्च गुणिनि शेरते। अर्थात गुणाः अत्र प्रयोजकाः, गुणिनः अत्र प्रयोज्याः भवन्ति। तो गुणान् गुणी अतिशेते, गुणान् गुणी अतिशेते इति एकः पक्षः। अतिशाययति, अतिशयेन स्थापयति। पूर्वं गुणानां प्रयोजकत्वम् उक्तं, पश्चात् गुणिनः प्रयोजकत्वम्। अर्थात प्रथमे उदाहरणे गुणानां प्रयोजकत्वं वर्तते। द्वितीय उदाहरणे तत्र पूर्वं गुणानां प्रयोजकत्वं, क्षम्यतां, पूर्वं गुणानां प्रयोजकत्वं कथितं, पश्चात् गुणिनां प्रयोजकत्वं कथितम् इति तात्पर्यमस्ति। अत्र गुणाः गुणिनं प्रयोजयन्ति इति प्रथमः पक्षः। द्वितीयः पक्षः गुणिनः गुणान् प्रयोजयन्ति इति द्वितीयः पक्षः वर्तते। अतएव अत्र उक्तम् अस्ति गुणी वा गुणसंयोगात् गुणो वा गुणिना यदि, एवं रूपेण तत्र कारिकायां कथितं वर्तते। अग्रे तावत् यः ग्रन्थः भाष्यकारस्य वर्तते, शेत्यर्थः कारितार्थो वा निर्देशो अयं समीक्षितः। तो प्रकृत्यर्थः ण्यर्थोऽपि तच्चात्र गृह्यते। शेत्यर्थः अत्र प्रकृत्यर्थः, कारितार्थः अत्र ण्यर्थः। तो शेत्यर्थः कारितार्थो वा निर्देश, अयं तत्र यह निर्देशः अयं शेत्यर्थः अर्थात् प्रकृत्यर्थः, कारितार्थः अर्थात् ण्यर्थः। तत्र उभौ अपि एतौ अर्थौ यौ वर्तेते, तत्र यौ तादृशाः निर्देशाः तत्र समीक्षिताः। अग्रे यत् उक्तं शेत्यर्थे नास्ति वक्तव्यं कारितार्थे ब्रवीम्यहम् इत्यस्य किं तात्पर्यम्? शेत्यर्थे नास्ति वक्तव्यम् इत्यस्य तात्पर्यम् एवमस्ति, यतो हि शेत्यर्थः यः प्रकृत्यर्थः वर्तते स स्वयमेव प्रसिद्धः वर्तते। तस्य व्याख्यानं तु स्वयमेव कृतं वर्तते मूलग्रन्थे। अतः तस्मिन् विषये न किञ्चित् वक्तव्यं वर्तते। तर्हि वक्तव्यं किं वर्तते? यस्य कथनं कुत्रापि नास्ति। स च अर्थः कः? कारितार्थं ब्रवीमि ते, कारितार्थं तौ कथयामि। एवं तत्र उक्तं वर्तते। अपरः यः ग्रन्थः वर्तते गुणी वा गुणसंयोगात् गुणो वा गुणिना यदि, एतस्य किं तात्पर्यं वर्तते? अत्र एवमस्ति गुणसम्बन्धात् गुणान् अतिशेते, गुणिसम्बन्धात् गुणो वा अतिशेते। अर्थात् गुणसम्बन्धात् गुणिनम् अतिशेते। तत्र गुणाः यत्र प्रयोजकाः भवन्ति, तत्र गुणवान्, तत्र गुणी यः वर्तते तस्य अतिशयनं भवति। तो गुणसम्बन्धात् गुणवान् अतिशेते। यदा तत्र गुणिसम्बन्धात् गुणो वा अतिशेते, तो गुणी अत्र प्रयोजकः भवति, गुण अत्र प्रयोज्यः भवति। एवं रूपेण गुणी वा गुणसंयोगात् गुणो वा गुणिना यदि, एवं रूपेण उक्तम् अस्ति। अभिव्यज्यते संयोगात्, यदा संयोगात् सः अर्थः अभिव्यज्येत, अभिव्यज्येत नाम प्रकृष्टत्वेन अभिव्यज्येत, तदा किं भवति? तदा कारितार्थः भविष्यति। गुणः गुणान् अतिशायति, गुण्यपि गुणम् अतिशायति। अत्र उभयत्र ण्यर्थस्य ज्ञानं जायते। एवं अत्र एतस्य सम्पूर्णस्य भाष्यग्रन्थस्य अत्र व्याख्यानं कैयटेन विहितम्। अत्र यः ग्रन्थः अत्र कैयटस्य वर्तते, यत्
अभिव्यज्येत प्रकृष्टत्वेन अभिव्यज्येत इत्यर्थः। तो प्रकृष्टत्वेन तस्य किं तात्पर्यं भवति? तो इतराभिभव कर्तृत्वेन प्रतीयते इति ण्यर्थः प्रेरणार्थश्च वर्तते। एवं रूपेण एतस्य तात्पर्यम् अत्र नागेशः कथितवान्। अग्रे तावत् पुनः अपि विचारः प्रवर्तते। कश्च स विचारः अत्र इह अस्यापि सूक्ष्माणि वस्त्राणि अस्यापि सूक्ष्माणि वस्त्राणि इति परत्वात् आतिशायिकः प्राप्नोति। अत्र कौ द्वौ जनौ वर्तेते। तत्र उभवपि जनौ सूक्ष्मे वस्त्रे तत्र धारयतः। तस्मिन् विषये प्रश्नः आगतः यत् अयमपि सूक्ष्माणि वस्त्राणि धारितवान्, अयमपि सूक्ष्माणि वस्त्राणि धारितवान्, अत्र आतिशयिकत्वं कथं प्राप्नोति? उभयत्र सूक्ष्मवस्त्रत्वस्य सत्त्वात् अत्र अनेन किम् आयाति? अन्योः कश्चन एवं भूतः वर्तते यस्य वस्त्राणि सूक्ष्मतराणि सन्ति। अतः सूक्ष्मवस्त्रतराणि इति कथनाय अयं प्रकर्षः अत्र सूच्यते। यह अस्यापि सूक्ष्माणि वस्त्राणि अस्यापि सूक्ष्माणि वस्त्राणि परत्वात् परत्वम् अन्यस्य यस्य पश्चात् कथनं यस्य वर्तते तस्य वस्त्रेषु सूक्ष्मत्वम् अभि तत्र व्यज्यते। अतएव अत्र कैयटः प्रतिपादयति अत्र सूक्ष्मतर वस्त्र इति प्राप्नोति सूक्ष्मवस्त्र तर इति चेष्यते। सूक्ष्मतर वस्त्रः इति प्राप्नोति सूक्ष्मतर वस्त्रः कथनीयं किं वर्तते? सूक्ष्मवस्त्रतरः इति चेष्यते। तो अत्र प्रकर्षस्य अन्य पदार्थं प्रति विशेषणत्वस्य च युगपद विवक्षायाम् अत्र विप्रतिषेधोपपत्तिः भवति। अन्य पदार्थ इति विशेषणत्वस्य च सूक्ष्मतर सूक्ष्मवस्त्रः सूक्ष्मं वस्त्रम् अस्ति अस्य इति सूक्ष्मवस्त्रः अतिशयः सूक्ष्मवस्त्रः इति सूक्ष्मवस्त्रतरः एव रूपेण अत्र एतस्य अन्य पदार्थे अत्र प्रकर्षस्य ज्ञानं भवति। इत्थम् अत्र बहुव्रीहिसमासेन इति अत्र प्रयोगः कृतः वर्तते। तो यदा तत्र यह अस्यापि सूक्ष्माणि वस्त्राणि अस्यापि सूक्ष्माणि वस्त्राणि इति यद्यपि अत्र तरवादेः प्रयोगः नास्ति तथापि परत्वात् परस्य आतिशयिकत्वं गम्यते इति रीत्या अत्र परस्य सूक्ष्मवस्त्रतर इति ज्ञायते इति तात्पर्यं भवति एतस्य। अग्रे तत्र वार्तिकं जायते अतिशायने बहुव्रीहौ उक्तम्। अतिशायने बहुव्रीहिसमासः कथितः। किम् उक्तम्? पूर्वपदातिशये आतिशायिकत्वात् बहुव्रीहि सूक्ष्मवस्त्रतराद्यर्थः। पूर्वपदातिशये पूर्वपदस्य अतिशये आतिशायिकत्वात् तत्र बहुव्रीहि तेन कस्य लाभः भवति? सूक्ष्मवस्त्रतराद्यर्थः तत्र लभ्यते। उत्तरपदातिशये अतिशायकः बहुव्रीहि बहुवाढ्यतराद्यर्थः भवति इति वार्तिकद्वयं स्मारयति। एतस्मिन् विषये अत्र कैयटः कथयति पूर्वप्रतिषेधेन अत्र तत्र आतिशयकः अर्थः अत्र गम्यते। उत्तरपदातिशय अर्थात् पूर्वविप्रतिषेधः उत्तरविप्रतिषेधः। यदा पूर्वस्य कथनं भवति परस्य च कथनं भवति तदा पूर्वविप्रतिषेधेन पूर्वस्य अतिशायिकत्वं गम्यते पूर्वपदातिशये। एवं तेन अत्र सूक्ष्मवस्त्रतराद्यर्थः अत्र ज्ञायते। उत्तरपदातिशये परत्वात् आतिशायकः बहुव्रीहि तो बहुवाढ्यतराद्यर्थः ज्ञायते। अर्थात एकस्य वस्त्रम् अतीव सूक्ष्मं वर्तते, एकस्य वस्त्रम् अति बहुमूल्यं वर्तते।
इति उभयोः अत्र अतिशयित्वं गम्यते। एवं रीत्या अत्र व्यवहारः भवति पूर्ववृत्तिषेधेन पूर्वस्य अत्र सूक्ष्मतरत्वं वस्त्रस्य सूक्ष्मतरत्वं गम्यते, अपरस्य तत्र बहुमूल्यता गम्यते। एवं उभयोः तत्र पूर्वविप्रषेधः परविप्रषेधः तेन अर्थद्वयस्य लाभः अत्र ज्ञायते। पूर्वविप्रषेधेन परविप्रषेधेन तत्र स्वरे विशेषः भवति। तरवन्तेन समासे बहोर्न वदुत्तरपदभूम्नि इति बहुवाढ्यतर शब्दः अन्तोदात्तः भवति। बहुव्रीहि तरपि सति तरपः पित्तत्वात् अनुदात्तत्वात् मध्योदात्तत्व प्रसंगः जायते। तथा कपि विशेषः बहुवाढ्यतर्कः इति तरवन्तेन समासे भवति बहुव्रीहि तरपि बहुवाढ्यतरः इति स्यात्। तदा तु अत्रैव पूर्वपदार्थातिशयः तदा बहुव्रीहि कृते तरप वेदितव्यः। तो अनया रीत्या अत्र स्वरे भेदः भवति। यदा अत्र बहुवाढ्यतरः इति शब्दः वर्तते, सः बहोर्न वदुत्तरपदभूम्नि इति सूत्रेण अत्र बहुवाढ्यतरः इति शब्दः अन्तोदात्तः भवति। बहुव्रीहे तरपि सति चेत् तरपः पित्वात् अनुदात्तत्वात् मध्योदात्त प्रसंगः भवति। तथा कप विशेष अर्थात शेषात् विभाषा सूत्रेण यदा कप प्रत्ययः क्रियते तदा बहुवाढ्यतर्कः इति यः शब्दः भवति। तदा बहुवाढ्यतर्कः इत्यत्र तरवन्तेन समासे भवति। बहुव्रीहेस्तरपि बहुवाढ्यकतरः इति स्यात्। अर्थात बहुवाढ्य इति कप पूर्वं भवति तरप पश्चात् भवति। तदा तो बहुव्रीहे तरपि बहुवाढ्यकतरः इति स्यात्। तो तरप इति प्रत्ययः यः भवति तर्हि मध्योदात्तता अस्य भवति। अन्त्यस्य तत्र अनुदात्तत्वात्। यदा तु अत्रैव पूर्वपदार्थातिशयः तदा बहुव्रीहौ कृते तरपि वेदितव्यः। यदा बहुव्रीहि कृते तरप भवति तो तरप तत्र पित्वात् अनुदात्तौ सुपितौ इति कृत्वा अत्र अनुदात्तः भवति तर इति, तर्हि मध्ये उदात्तता भवति पश्चात् अनुदात्तः भवति इति सिद्ध्यति। अग्रे तावत् पुनः विचारः प्रवर्तते। ये त्रीणि शुक्लानि वस्त्राणि प्रकर्षापकर्षयुक्तानि सन्ति। तत्र पूर्वम् अपेक्ष उत्तरे द्वे तरवन्ते तत्र द्वयोः तरवन्तयोः एकस्मात् प्रकर्षयित्वात् शुक्लतर शब्दात् उत्पत्तिः प्राप्नोति, शुक्ल शब्दादेव इष्यते। अर्थात ये त्रीणि वस्त्राणि त्रीणि शुक्लानि वस्त्राणि सन्ति प्रकर्ष अपकर्ष युक्तानि। अत्र किं स्यात्? अत्र यथा प्रयोगः पूर्वं कृतः वर्तते। अत्र वस्त्रं सूक्ष्मवस्त्रं तत्र अत्र वस्त्रं सूक्ष्मवस्त्रं सूक्ष्मवस्त्रतरम् इति एव रूपेण अत्र ज्ञायते। अतः अत्र सूक्ष्मं वस्त्रं सूक्ष्मतरवस्त्रम् एवं अत्र स्वरूपं भवति एतेषां वस्त्राणां। तो अवयवधर्मेण समुदायस्य व्यपदेशः। अत्र वस्तुतः अवयवस्य धर्म वर्तते किन्तु समुदायत तत्र व्यपदेशः व्यवहारः भवति। तत्र प्रथमम् अपकर्षयुक्तं सामान्य रूपेण वर्तते वस्त्रमिति। मध्यमं पूर्वापेक्षा प्रकर्षयुक्तम् अर्थात अत्र सूक्ष्मतरम् तत्र अनयः तत्र अतिशय प्रकर्षयुक्तं वर्तते। तो प्रथमम् अपकर्षयुक्तं, मध्यमं पूर्वापेक्षा प्रकर्षयुक्तं, अन्त्यापेक्षया अपकर्षयुक्तं, अन्त्यं तु प्रकर्षयुक्तम् एव। तो एवं रीत्या अत्र वस्त्रत्रयस्य कथनम् अत्र कृतं वर्तते। अतएव तत्र द्वयोः तरवन्तयोः एकस्मात् प्रकर्षयुक्तात् शुक्लतरा शब्दात् उत्पत्तिः प्राप्नोति। तत्पूर्वापेक्षा द्वयोः प्रकृष्टत्वात् शुक्लतरत्वं तयोः एकतरस्य अन्यतरापेक्षया प्रकर्षविवक्षायां तरवन्तात् तरप उत्पत्ति प्रसंगः।
सूक्ष्मं वस्त्रं, सूक्ष्मतरं वस्त्रं, सूक्ष्मतर वस्त्रतरम। तो एवं अत्र स्वरूपं प्रयोगस्य भवति। अत्र कैयटः नागेशः एतस्य विषये कथयति, त्रयाणामपि प्रकर्षोपकर्षो भययोगः कथम् इति प्रतिपादितम् अवयवधर्मेण समुदायस्य व्यपदेशः। क्वचित् अवयवे प्रकर्षयोगः, क्वचित् अपकर्षस्यैव प्रकर्षयोग अपकर्षस्य वियोगः, क्वचित् उभयोः त्रयात्मक समुदाय तदुत्पत्तिः वर्तते। एवं एतस्य विचारः अत्र कैयटेन नागेशेन च विहितः वर्तते भाष्यग्रन्थे। अग्रे तावत् वार्तिकं भवति। तद्वार्तिकम् अतिव्याप्ति वारणाय वर्तते। शुक्लतरस्य शुक्लभावात् प्रकृतेः प्रत्ययविज्ञानम्। अर्थात शुक्लं शुक्लतरम् एतौ उभावपि शब्दौ शुक्लस्यैव वाचकौ वर्तेते। शुक्लतरस्य शुक्लभावात् प्रकृतेः प्रत्ययो विज्ञायते। शुक्लतर शब्दे शुक्ल शब्दः अस्ति, तस्मात् उत्पत्तिर्भविष्यति इति तत्र पूर्वम् उच्यते। तद्विषये भाष्यकारः कथयति, नैतद् विवदामहे शुक्लतर शब्दे शुक्ल शब्दः अस्ति नास्ति वा। अत्र अयं विवादः नास्ति। यथा शुक्ल शब्दे शुक्ल शब्दः वर्तते तथैव शुक्लतर शब्देपि शुक्ल शब्दः वर्तते। सः शुक्लः अस्ति नास्ति वा इति विवादः नास्ति। तर्हि किं विवादः कः विवादः वर्तते? शुक्लतर शब्दोऽपि अस्ति ततः उत्पत्तिः प्राप्नोति। अर्थात् शुक्लतर शब्दोऽपि वाचकः वर्तते, यस्यार्थ तस्मिन् अर्थे शुक्ल शब्दः सो विवाचकत्वेन अस्ति इति कथनस्य तात्पर्यं वर्तते। तो अनिष्टमपि प्राप्नोति सत्याम् अभीष्टा सिद्धौ इत्यर्थः। अत्र यद्यपि शुक्ल शब्दे शुक्लत्वं वर्तते तथापि बोले शुक्लोत्पत्तिः अत्र सम्पाद्यते इति कृत्वा अत्र अनिष्टस्य उपपत्तिः इति कथनस्य तात्पर्यम्। अतएव शुक्लतर शब्दोऽपि अस्ति ततः उत्पत्तिः प्राप्नोति इति अनिष्टस्य प्रसंगः। तद्विषये अत्र भाष्यकारः समादधाति, तदन्ताच्च स्वार्थे छन्दसि श्रेष्ठतमाय इति। अर्थात तरवन्तात् अतिशायकान्तात् स्वार्थे छन्दसि अतिशायिकः प्रत्ययः दृश्यते। यथा देवो वा सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। यद्यपि अत्र श्रेष्ठ शब्दः अतिशयः श्रेयान् इति श्रेष्ठः, एवं रूपेण अत्र अतिशयेन प्रशस्यः इति श्रेष्ठः इति श्रेष्ठ शब्दः अत्र अतिशय अर्थे तत्र इष्ठन् प्रत्यय कृते सिद्ध्यति। किन्तु पुनः अत्र स्वार्थे तम प्रत्ययः विधीयते श्रेष्ठतमाय कर्मणि इति। तो तदन्तात् अतिशायिकान्तात् स्वार्थे छन्दसि आतिशायिकः प्रत्ययः दृश्यते। देवो वा सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे एवं रूपेण वेदे भवति। श्रेष्ठतमा इत्यस्य अत्र अतिशयातिशय श्रेयः श्रेयान् इत्यर्थः नास्ति, तस्यापि अर्थः श्रेष्ठः इत्येव वर्तते। यतोहि तत्र तम प्रत्ययः स्वार्थे वर्तते न तु अतिशायार्थे वर्तते इति तात्पर्यं वर्तते। अतएव कैयटः तस्य व्याख्यानं करोति श्रेष्ठतमाय अर्थात् श्रेष्ठः इत्यर्थः। अग्रे अत्र शङ्कते नागेशः, ननु श्रेष्ठतमाय इत्यादौ अतिशायनिकात् दृश्यते स एव अत्र कथं तस्य अनिष्टता एतस्मिन् विषये प्रतिपादे। तदन्ताच्च स्वार्थे एवंच लोके अन्यत्र तरवाद्यन्तात् अतिशये तर प्रत्ययः क्रियते सः अनिष्ट प्रयोगः भवति। अतः तादृशः प्रयोगः न करणीयः इति भाष्यकारस्य आशयः इति नागेशः समाहितवान्। एवं तर्हि मध्यमात् शुक्ल शब्दात् पूर्वपरापेक्षात् उत्पत्तिः वक्तव्या। मध्यम च शुक्ल शब्दः पूर्वम् अपेक्ष प्रकृष्टः वर्तते, परम् अपेक्ष न्यूनः वर्तते। अतः स मध्यमः भवति।
अर्थात प्रथमात् उत्कृष्टः उत्तरात् तत्र न्यूनः। तो न च न्यूनः प्रवर्तते, न्यूनः न प्रवर्त्यते। अथवा उत्पद्यतां लुक् भविष्यति, अथवा उत्पद्यताम् अत्र लुक् भविष्यति तस्य तम प्रत्ययस्य। न च शुक्लतर शब्दात् उत्पद्यमानः वाचकः स्यात्। यदा शुक्लतर इति शब्दात् पुनः तर्वोत्पत्तिः भवति तर्हि तस्य वाचकत्वम् अत्र भविष्यति। उच्यते न खलु बहुनां प्रकर्षे तरपा भवितव्यः। बहुनां प्रकर्षे तरप् प्रत्ययः न भवति, तर्हि कः प्रत्ययः भवति? तत्र उच्यते तम प्रत्ययः भवति। बहुनां प्रकर्षे तरपा भवितव्यं, न खलु अपि बहुनां प्रकर्षे तरपा भवितव्यं। तो केन भवितव्यं? तमपा भवितव्यम्। अर्थात यत्र द्वयोः प्रकर्षे तरप् प्रत्ययः, बहुनां प्रकर्षे तम प्रत्ययः इति तस्य तात्पर्यं वर्तते। पूर्वेण स्पर्धमानः अयं मध्यमः लभते सितः, परस्मिन् ऊनतामेति न च न्यूनः प्रवर्तते। पूर्वेण स्पर्धमानः अयं मध्यमः, अत्र सितः लभते, अतः सा मध्यमा भवति। पूर्वस्मात् अयम् उत्कृष्टः जायते, परन्तु परस्मिन् न्यूनतामेति इति न च न्यूनः प्रवर्तते, तस्य न्यूनता अत्र प्रवृत्तिर्नैव दृश्यते। अपेक्ष मध्यमः पूर्वाधिक्यं लभते सितः इत्येव तत्र तात्पर्यं वर्तते। अर्थात पूर्वापेक्षा अत्र सितत्वं यद् वर्तते तत् अधिकं वर्तते इत्येव तत्र लभ्यते। परस्मिन् न्यूनतामेति यथा मात्यः स्थिते नृपे, किन्तु परस्मिन् सति सः न्यूनतामेति। कथमिति चेत् यदा अमात्यः एकाकी भवति सः अन्यस्मात् श्रेष्ठः भवति, किन्तु नृपे स्थिते सः तस्मात् न्यूनः भवति। तथैव अत्र अयं यः परः सः पूर्वस्मात् श्रेष्ठः, तस्मादपि कश्चन परः वर्तते, तदपेक्षया सः मध्यमः यः भवति सः न्यूनः भवति इति तात्पर्यं वर्तते। किन्तु पूर्वस्मात् श्रेष्ठः इत्येव प्रतिपादने तात्पर्यं वर्तते, न तु परस्मात् अवरः इत्यस्य तात्पर्यं वर्तते। अथवा इत्युक्ता अत्र उच्यते परस्मिन् न्यूनतामेति यथा मात्यः स्थिते नृपे अस्तु वापि तरः तस्मात् नाप शब्दः भविष्यति। अथवा भवतु नाम अयं स्वतः परस्मात् अवरः, तथापि तत्र अपशब्दः प्रयोगः न भविष्यति। वाचकश्चेत् प्रयोक्तव्यः, वाचकश्चेत् प्रयुज्यताम्। चेत् तस्य वाचकः वर्तते तर्हि तस्य प्रयोगः करणीयः, और चेत् वाचकश्च सः वर्तते तर्हि तस्य प्रयोगोऽपि करोतु नाम इति तात्पर्यं वर्तते। कैयटः एतस्य तात्पर्यं सम्यक् विदधाति। सः कथयति मध्यमावाचिनः शुक्लदन्त्येभिधेये अत्र प्रत्ययः वक्तव्यः शुक्लमतिशेते शुक्लतरः इति। अनेन च वक्तव्येन तर्ककौण्डिन्यायेन तृतीय शुक्लवाचिनः शुक्लतर शब्दात् उत्पत्तिर्बाध्यते। मध्यम च शुक्लः पूर्वापेक्षया शुक्लतरः भवति, तृतीयापेक्षया तु न्यूनत्वात् शुक्ल एव भवति, न तो शुक्लतरः। शुक्ल शब्दादेव मध्यम शुक्लवाचिनः प्रत्ययः अत्र वक्तव्यः इत्यर्थः। न च न्यूनः प्रवर्तितः तात्पर्यं भवति स्वगत प्रकर्षापेक्षायां तथितोत्पत्तौ इत्यर्थः, तत्र न्यूनता न भवति। ततश्च पूर्वं तद्धितान्त एव शुक्ल शब्दः तृतीये शुक्ले अभिधेये प्रत्ययम् उत्पादयति इत्यर्थः। पूर्वं ततश्च पूर्वम् अतद्धितान्त एव शुक्ल शब्दः, तत्र अतद्धितान्त एव शुक्लः शब्दः तृतीये शुक्ले अभिधेये प्रत्ययम् तत्र शुक्लतरः इति प्रयोगः जायते। यदुक्तम् अत्र लुक् भविष्यति इति। लुक् भविष्यति इति विषये अत्रोच्यते यत् गतार्थत्वात् अप्रयोगः, तस्य अर्थस्य संप्राप्तत्वात् प्रयोगः न भवति इति लुक् भविष्यत्यस्य तात्पर्यम्। तो गतार्थत्वात् अप्रयोगेव लुक् एवं नास्ति यत् तस्य प्रयोगं विधाय पुनः पश्चात् तस्य लुक् करणीयम्, अपितु तस्य अर्थस्य गतार्थत्वात् तस्य प्रयोगः न भवति इति कृत्वा एव सः लुक् शब्देन उच्यते। एकेनैव तरपा
आद्य मध्यम शुक्लापेक्ष तृतीय प्रकर्षस्य प्रतिपादनात् तत्र एक एकेनैव तर्पः अर्थात एकेनैव तर्प प्रत्ययेन आद्य मध्य शुक्लापेक्षया तृतीयस्य प्रकर्षस्य प्रतिपादनं भवति। न चेति इत्यस्य न च शुक्लतर शब्दात् उत्पद्यमानः वाचकः स्यात् इति विषये अत्र उच्यते। शुक्लतर शब्दस्य प्रयोगाभावात् अवाचकत्वं शुक्लतर शब्दस्य प्रयोगः न भवति इति कृत्वा अत्र वाचकत्वं तस्य न सिद्ध्यति। अग्रे तावत् यद् भाष्यं वर्तते न खल्व बहूनां प्रकर्षे तर्पा भवितव्यम्। अत्र कैयटः प्रतिपादयति यदि तावत् त्रयाणाम् अन्यतमस्य प्रकर्षः विवक्ष्यते तदा शुक्लतमम् इति प्रयोगः करणीयः न तो शुक्लतरम् इति। अथ पूर्वम् अनपेक्षद्वयोः अन्यतरस्य प्रकर्षः विवक्षा तदा पूर्वानपेक्षायां मध्यमं शुक्लमेव भवति। किं तात्पर्यम् एतस्य कैयट कथनस्य? यदि त्रयाणाम् अन्यतमस्य प्रयोगः विवक्ष्यते तदा शुक्लतमत्वम् इति करणीयं न तो शुक्लतरम् इति भवति। किंतु यत्र पूर्वम् अनपेक्ष द्वयोः अन्यतरस्य प्रकर्षः विवक्षा तदा पूर्वानपेक्षायां मध्यम तत्र शुक्लमेव भवति तत् शुक्लतरं न भवति। तत् तृतीयं यद् वर्तते तत् शुक्लतरं भवति इति तात्पर्यं वर्तते। न तु शुक्लतरम् इति शुक्लशब्दादेव उत्पत्तिः भवति तेन सिद्धः शुक्लतरः। तात्पर्यमेवं वर्तते पूर्वापेक्षया मध्यमस्य शुक्लतरत्वं किंतु तृतीयापेक्षया मध्यमस्य केवलं शुक्लत्वमेव वर्तते। प्रथमापेक्षया शुक्लतरत्वं तत्र अपरापेक्षया मध्यमस्य शुक्लत्वमेव वर्तते। अतः मध्यमापेक्षया तृतीयस्य शुक्लतरत्वम् एवमेव प्रथमापेक्षया मध्यमस्य शुक्लतरत्वम् इति सर्वेषां तत्र एककालावच्छेदेनैव अपेक्षता न भवति इति कृत्वा अत्र शुक्लतर इति शब्दस्य प्रयोगः दर्शितः। लुग् भविष्यति गतार्थत्वात् प्रयोगिति उपादितमेव न चेत् यत्र शुक्लतरस्य प्रयोगः अवाचकत्वम् इत्यपि आगतम्। अग्रे तावत् अत्र कारिकार्थः अत्र उच्यते। पूर्वोक्तार्थ संग्रह श्लोकः अयं वर्तते। स्पर्धमा पूर्वेण स्पर्धमानोऽयं मध्यमो लभते सितः। सितः नाम शुक्लः शुक्लत्वं प्राप्नोति। पूर्वेण स्पर्धना तदपेक्षा उत्तरं प्रकर्षं लभते। परस्मिन् न्यूनतामेति न च न्यूनः प्रवर्तते किंतु तस्य मध्यमा सितः लभते परस्मिन् न्यूनतामेति। परस्मिन् तत्र न्यूनता भवति। तो परस्मिन् न्यूनता भवति अर्थात तृतीयापेक्षा तस्य न्यूनता आयाति। परस्मिन् न्यूनतामेति यथा वाक्यस्थे अपेक्ष मध्यमा पूर्व आधिक्यम लभते सितः। अपेक्ष अर्थात पूर्वेण समानार्थः दृष्टान्तोपादनाय पुनः तस्य कथनं वर्तते। अग्रे यः वर्तते अत्र अस्तु वापि तरस्तस्मान्नापशब्दो भविष्यति। एतस्य किं तात्पर्यं? गतार्थत्वात् लुग् भावात् वाचकश्चेत् प्रयोक्तव्यः इति यदा भवान् मन्यते तदा शुक्लतरम् इति यदि वाचकः तदा तस्य प्रयोगः करोतु न तु तः सः वाचकः भवति तस्मात् तस्य प्रयोगः न करणीयः यतो हि तादृशः अर्थः न क्वचिदपि उच्यते। एवं एतस्य विषये अत्र विचारः दर्शितः। अत्र भूयान् एवं भूतः विचारः एतस्मिन् सूत्रे समागतः। अतः अनेन अयमेव तत्र सिद्धान्तः ज्ञायते। अतिशयिता यत्र भवति तत्र तमप्रत्ययः इष्ठन् प्रत्ययः भवति। विष्णु अतिशयित विष्णु बहुषु एकस्य प्रकर्षबोधने अत्र तमप्रत्ययः इष्ठन् प्रत्ययः भवति। द्वयोः प्रकर्षबोधने तरप्रत्ययः भवति। यदा त्रयः भवन्ति तदा पूर्वापेक्षया परस्य प्रकृष्टत्वम् एवमेव तत्र मध्यमस्यापि तदपेक्षा परस्य उत्कृष्टत्वं वर्तते। अतः तृतीयापेक्षया द्वितीयस्य मध्यमस्य तत्र सामान्यं स्वरूपं वर्तते तस्य न्यूनता बोधते अपकर्षः बोध्यते। एवमेव प्रथमापेक्षया मध्यमस्य
तत्र प्रकर्षः बोध्यते। तो यत्र प्रकर्षबोधः तत्र तरप् प्रत्ययः, यत्र अपकर्षबोधः तत्र सामान्येन शब्दस्य प्रयोगः। एवं रूपेण अत्र विचारः समागतः, यस्य सम्यक्तया प्रतिपादनं भगवता भाष्यकारेण अत्र विहितं, यस्य व्याख्यानं तत्र महामहोपाध्यायेन कैयटेन एवमेव महामहोपाध्यायेन अत्र नागोजीभट्टेन कृतं वर्तते। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।